श्रीगोमात्रे नमः। अद्य दिवसः तिथिवारनक्षत्रम् आङ्ग्लेयसंवत्सरप्रकारेण 26अधिक-द्विसहस्रतमे वर्षे फेब्रवरि मासे 8 दिनाङ्कः आदिवासरः। इदानीं सनातनपञ्चाङ्गप्रकारेण श्रीविश्ववसुनामसंवत्सरे उत्तरायणे शशिऋतौ माघमासे कृष्णपक्षे बौलसप्तम्यां तिथौ भानुवासरे स्वातिनक्षत्रे। माघपादिवासरः सूर्यभगवानस्य अत्यन्तप्रीतिदिवसः। एषा भगवान् आरोग्यदातः। सर्वेषामपि शुभरविवासरः शुभमस्तु तदास्तु। अधुना अहम् अर्कभगवानस्य प्रीत्यर्थम् एकं श्लोकं पठामि। दुःखदारिद्र्यनाशाय श्रीविष्णोस्तोषणाय च प्रातस्नानं करोमद्य माघे पापविनाशनम्। दारिद्र्य-दुःखनाशनार्थं श्रीमहाविष्णुः प्रीत्यर्थं सर्वपापनिवारणार्थं च अस्मिन् पवित्रमाघमासे रविवासरे प्रातःकाले स्नानं स्नात्वा जलेन अर्घ्यं दात्वा श्रीविष्णुः नामस्मरणं बहु पुण्यप्रदम्।